तस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु फालमर्तेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः गृणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वं वागीश्वरः पातु कन्दरांशितिकन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्दौ विश्वदुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्ता शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूता पिशाचाद्यः त्रैलोक्ये विचरन्ति ये दुराधाषु पलायन्ते शिवनामाभिरक्षणात् अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगेन्द्रो याज्ञवल्क्यः तथा लिखित् इति श्री याज्ञवल्क्य प्रोक्तं శివరక్షాస్తోత్రం సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆఫర్ ప్రోడక్ట్స్ కోసం డిస్క్రిప్షన్లో ఇచ్చిన నా టెలిగ్రామ్ లింక్ని క్లిక్ చేయండి.